सत्यं तपो ज्ञानमहिंसतां च विद्वत् प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। सत्यं सत्यं तपो तपो ज्ञानमहिंसतां ज्ञानमहिंसतां च च विद्वत्प्रणामं विद्वत्प्रणामं च च सुशीलतां च सुशीलतां च एतानि एतानि यो यो धारयते धारयते स विद्वान् स विद्वान् न तत्र न तत्र शास्त्राध्ययनं शास्त्राध्ययनं हि कारणम्। हि कारणम्। सत्यं तपो ज्ञानमहिंसतां च सत्यं तपो ज्ञानमहिंसतां च सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च विद्वत्प्रणामं च सुशीलतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् एतानि यो धारयते स विद्वान् एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। न तत्र शास्त्राध्ययनं हि कारणम् न तत्र शास्त्राध्ययनं हि कारणम्। सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्। सत्यं तपो ज्ञानमहिंसतां च विद्वत्प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्।
सत्यं तपो ज्ञानमहिंसतां च विद्वत् प्रणामं च सुशीलतां च एतानि यो धारयते स विद्वान् न तत्र शास्त्राध्ययनं हि कारणम्।